दशकं 11 सनकादीनां वैकुण्ठप्रवेशः। क्रमेण सर्गे परिवर्तमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनुपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः। भवद्दिदृक्षून् भवनं विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रितौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्। तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानविराममूर्त्या। प्रसाद्य गीर्भिः स्तुवतो मुनीन्द्राम् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः। त्वदीयवृत्त्यावत कश्यपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाभिवान्यौ। हिरण्यपूर्वकशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्दां निजवासनान्दौ। तयो हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विदनन् गदावान्। ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयन् स्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्दिरोगान् मरुदालयेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 12 वराहावतारः। स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां सृष्टा रमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके। कष्टं प्रजा सृजति मय्यवनी निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मुनिना स्वयम्भुः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत्। हा हा विभो जलमहं यपिवं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभव शिशुकोलरूपी। अङ्गुष्टमात्रवपुरत्पतितः पुरस्तात् भूयोत कुम्भिसदृश समजृम्भतास्त्वम् अभ्रेथताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहस्रूनुभिः स्वैः। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थं विचिन्तयति गातरिशैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम्। तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणध्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम्। ऊर्ध्वप्रसारि परिधूम्रविदूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलद परिपूर्णदक्ष्णा स्तोतृन्मुनीन् शिशिरयन्नवतेरितत्वम्।
अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातु कानविगणन्यसुरारिकेटान् दंष्ट्राकुरेण वसुधामददासलीलम् अभ्युद्वरन्नतकरां दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्भूतघोरसलिलाज्जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात्। दशकं 13 हिरण्याक्षवधः। हिरण्याक्षं तावद् वरद भवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्गापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दस्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विघ्नन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसवमुदयुक्तां मृदविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्वेन क्रीडन् घटघटरवोदूगुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्गे त्रुतममुं निरुन्द्या सञ्जातः प्रथममिति गात्रा जगदिशे गदोन्मर्ते तस्मिन् तव खलु गदायां दितिभुवो गदाघाताद् भूमौ झटिति पतितायामहभो मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि ददानोरुरुचिषे ततः शूलकालपतिमरुषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुदं स्वां समतनोत् गलन्माये स्माया त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवणिपातेन विदुते ततो मायाचक्रे विततगणघोषान्दमनसं गरिष्ठोभिर्मुष्टि प्रकृतिभिः अभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधि महाकाय सोऽयं तव चरणपादप्रमथितो गलद्रक्तो वक्त्राद् अपतदृशिभिः श्लाघितहतिः तदा त्वामुत्ताम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नद्वरतनुम् त्वयि छन्दो रोम त्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽङ्ग्रौ सृगपि वदने चोदरैडा ग्रहाचिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः
मुनीन्द्रैरित्यादि तव नमुकरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुकरसविहारी मधुरिपो निरुण्यारोगं मे सकलमपि वातालयपते। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। दशकं 14 कपिलावतारः। समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय। समये खलु तत्र कर्दमाख्यो द्रुहिणच्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवन्स्त्वामयुतं समासिषेवे। गरुडोपरि कालमेघक्रमं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीं कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुक्षतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्तममागति प्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया ददो प्रसादम्। स पुनस्त्वदुपासनप्रभावाद् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या। शतवर्षमतप्यतीत्य सोऽयं नवकन्यासमवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवासीत्। निजभर्तुर्गिराभवन्निषेवा निरतायाम तदेव देवहूत्यां कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने मत सर्वत्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगात्। दशकं 15 कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता अमृतकृदुपुरन्दे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिमदहङ्काराश्च मात्राश्च भूतानि अपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिगतगुणौघैः नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनै साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। विमलमतिरुपात्यैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः।
मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोग प्रत्यचित्तानुवृत्ति भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चिता तै कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठर किन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणात्वोपगामी मयि निहितमकामं कर्म तूत्कपतार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यां देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुभवनपुरेश त्वय्युपादस्त्वभक्तिं गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।